शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। यस्य त्रिवृदवक्त्राद्या पारिषद्या परशतं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये। व्यासं वसिष्ठनप्तारं शक्ते पौत्रमकल्मषं पराशरात्मजं वन्दे शुकतातं तपोनिधिं। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपाय विष्णवे सर्वजिष्णवे। यस्य स्मरणमात्रेण जन्मसंसारबन्धना विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे। ॐ नमो विष्णवे प्रभविष्णवे। श्रीवैशम्पायन उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरशान्तनवं पुनरेवाभ्यभाषत। युधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कं कमर्चन्तः प्राप्नुयुर्मानवा शुभम्। को धर्म सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धरा। श्रीभीष्म उवाच जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः। तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययं ध्यायन् स्तुवन् नमस्यंश्च यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरम् लोकाध्यक्षं स्तुवन् नित्यं सर्वदुःखातिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैरर्चेन्नरः सदा। परमं यो महत्तेज परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणम्। पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां योऽव्ययत्पिता। यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं याति पुनरेव युगक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहं। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ऋषिर्नाम्नां सहस्रस्य वेदव्यासो भगामुनिः छन्दोनुष्टुप् तथा देवो भगवान् देवकी
सुतः। अमृताशुद्भवो बीजं शक्तिर्देवकी नन्दनः। त्रिसामा हृदयं तस्य शान्त्यर्थे विनियुज्यते। विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम्। अस्य श्रीविष्णुर्दिव्य सहस्रनाम स्तोत्रमहामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषि अनुष्टुप् छन्दः। श्रीमहाविष्णु परमात्मा श्रीमन्नारायणो देवता। अमृताशुद्भवो भानुरिति बीजम् देवकी नन्दनसृष्टेति शक्ति। उद्भवः शोभनो देव इति परमो मन्त्र। शङ्खभृन्नन्दके चक्रीति कीलकम्। शारङ्गधन्वा गदाधर इत्यस्त्रम्। रथाङ्गपाणिरक्षुभे इति नेत्रम्। त्रिशामा शामग सामेति कवचम्। आनन्दं परब्रह्मवेयोनि ऋतुसुरचरत्कार इति नित्तन्धा। श्रीमीश्वरोपर्तिधालो श्रीमहाविष्णुपेतर्क सहस्रनाम जपि पारायण रे योगम्। विष्णुं विष्णुर्वशत्कार इत्यन्तश्शाखां नमः। आवृतां शुद्धर भानुरिथे कर्कनेत्रां नमः। ब्रह्मण्यो ब्रह्मकृ ब्रह्मैकिमर्थमाथं नमः। सुवर्णबिम्बोरक्षोभयति अलामिदाध नमः। विनिशोरिनिशस्वप्रेत्यकवुष्टिदाथ नमः। रथावपाणिरक्षोध्यायति करकलकर्पष्टाथ नमः। ईशान प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः। हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः। ईश्वरो विक्रमी धन्वी मेधावी विक्रमाभक्रमः। अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान्। सुरेश शरणं शर्म विश्वरेताः प्रजाभवः। अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः। अजः सर्वेश्वरः सिद्धसिद्धिः सर्वादिरच्युतः। वृषा कपिर्मेयात्मा सर्वयोगविनिसृतः। वसुर्वसुमनाः सत्यः समात्मा संहितः समः। अमोघपुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। रुद्रो बहुशिरा बभुर्विश्वयोनिः शुचिश्रवाः। अमृतशाश्वतस्थाणुर्वरारोहो महातपाः। सर्वग सर्वविद्भानुर्विश्वक्सेनो जनार्दनः। वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः। लोकाध्यक्षः सुराध्यक्ष धर्माध्यक्ष कृताकृतः। चतुरात्मा चतुर्व्यूहश्चतुर्वंशश्चतुर्भुजः। भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः। अनघो विजयो जेता विश्वयोनिः पुनर्वसुः। उपेन्द्रो वामनः प्रांशुर्मोघशुचिरूर्जितः।
अतीन्द्रसङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधु अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देशवपुः श्रीमान् मे आत्मा महादृधिः महेश्वासो महीभर्ता श्रीनिवासः सताङ्गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनोहस्स सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंह सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्शनशास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः निमिषो निमिषस्रग्गी वाचस्पतिरुदारधि अग्रणी ग्रामणि श्रीमान् न्यायो नेता समीरण सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपात् औवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः अहः संवर्तको वह्निरनिलो धरणीभः सुप्रसादः प्रसन्नात्मा विश्वधृक् विश्वभुग्विभुः सत्कर्ता सत्कृतः साधुर्जघनुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्टः शिष्टकृच्छुचिः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः वृषा हि वृषभो विष्णुर्वृषपर्वा वृषोदः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः क्षितिविष्टः प्रकाशनः ओजस्तेजोद्युतिधरः प्रकाशात्मा प्रतापनः रिद्धस्पष्टाक्षरो मन्त्रश्चन्द्रांशर्भास्करद्युतिः अमृतांशुद्भवो भानुश्शशबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो ननः कामः कामकृत्पान्तः कामः कामप्रदः प्रभुः युगादिकृद्युगावर्तो नैकमायो महाशनः अदृश्योदब्बरूपश्च सहस्रजिगदुल्कजत् अष्टोदशिष्कशिष्केष्कशिखं बहुशो विशः क्रूरः क्रोधतित्कर्ता विश्वबाहुर्महीधः अच्युतः प्रकितप्रारः प्रारदवासवाञ्चः अपामितिरधिष्ठानो प्रमत्तः प्रतिष्ठितः स्कन्दस्कन्दधरो धुर्यो मरदो वायुवाहरः आसुदेवो बृहत्थानुरादिदेवः पुरन्धरः अशोकस्ताररस्तारशूरशाभिर्जमेश्वरः अनुकूलशतावर्पः परिणिपद्मविहेशः पद्मनाभोररिन्दाक्ष पद्मवर्पश्यरेयभट महरिभृद्धो वृद्धार्पा महोषो वरदध्वजः भतुलः शर्घो भीमः समयक्ता हरिहरः सर्वलक्षणलक्षण्यो लक्ष्मीवंशनिकुञ्जः अक्षरो रोहितो नार्गोहितनभावो नरुत्सः महीधरो महाभावो नैगवाननिपाशनः अभवच्चोहरो नेवश्रीगर्भः परमेश्वरः श्रीद श्रीनिवास श्रीनिधि श्रीविभावम श्रीधन श्रीकर श्रेय श्रीमान लोकत्रया श्रेयः
शतकोशस्वङ्गः शतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मो विधेयात्मा सत्कीर्तिच्छिन् न संशयः उदीर्णः सर्वतश्चक्षुर्निशः शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरभ ऋद्धुम्नो मितविक्रमः कालनेमिनिहावीरः शौरिः शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशवः केशिहा हरः कामदेवः कामपालः कामीकान्तः कृतागमः अनिर्देशवपुर्विष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद् ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्मकृद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहव्यः स्तप्यस्तव प्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णपूरयिता पुण्यः पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदोः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गति सत्कृति सत्ता सद्भूति सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामोनः भूतावासो वासुदेवः सर्वासु निलयो नलः दर्पः दर्पदो दृप्तो दुर्धरोऽथा पराजितः विश्वमूर्तिर्महामूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिः शताननः एकोनैकः स्तवः कः किन्यत्तत्पदमुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरः विषमः शून्यो कृताशीरचलशलः अमानिमानदो मान्युलोकस्वामी त्रिलोकभक् सुमेधा मेधजो धन्यः सत्यमेधाधराधर तेजो वृषो युतिधर सर्वशस्त्रभितावर्धनः दृग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्भूति चतुर्बाहु चतुर्व्यूश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात समावर्तो निवृत्तात्मा दुर्जयो दुर्तिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकसारङ्गसुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भव सुन्दर सुन्दोरत्ननाभ सुलोचनः अर्को वाजसन शृङ्गी जयन्तः
क्षोभ्य सर्ववागीश्वरेश्वरः महाहृदो आवहागर्तो महाभूतो महानिधिः कुमुदः कुन्दरकुन्दः कुर्जन्यः पावनोऽनिलः उमृताशो मृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतसिद्धः शत्रुजिच्छत्रुतापनः निग्रोधो दुम्बरोऽश्वत्थश्चानुरान्ध्रनिषूदनः सहस्रार्ची सप्तजिह्वः सप्तैधा सप्तवाहन अमूर्तिरनघोचिन्त्यो भयकृद्भयनाशन अनुर्बृहत्कृशस्थूलो गुणभृन्येनो महत् स्वकृतः स्वास्य तात्मगिशो वेशदाधरः चन्द्रार्कनक्षत्रा खन्दिशो भूर्महोदधिः वासुदेवस्य वीरेण विधृतानि महात्मनः ससुरासुरगन्धर्वं सयक्षोरगराक्षसं जगद्वशे वर्ततेदं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धि सत्त्वं तेजो बलं धृति वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञेव च सर्वागमानामाचारः प्रथमं परिकल्पते आचारप्रभवो धर्मो धर्मस्य प्रभुर्च्युतः ऋषयः पितरो देवा महाभूतानि धातवः जङ्गमाजङ्गमं चेदं जगन्नारायणोद्भवम् योगो ज्ञानं तथा साङ्ख्यं विद्याशिल्पादिकर्म च वेदाशास्त्राणि विज्ञानमेतत् सर्वं जनार्दनात् एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकशः त्रिलोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुगव्ययः इमं स्तवं भगवतो विष्णोर्व्यासेन कीर्तितं पठेद्य इच्छेत् पुरुषः श्रेयः प्राप्तुं सुखानि च विश्वेश्वरमजं देदं जगतः प्रभुम् अव्ययम् भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवम् न ते यान्ति पराभवम् ॐ नमः इति अर्जुन उवाच पद्मपत्रविशालाक्षपद्मनाभसुरोत्तमम् भक्तानामनुरक्तानां त्राता भवजनार्दनम् श्रीभगवानुवाच यो मानाम सहस्रेण स्तोतुमिच्छति पाण्डव सोऽहमेकेन श्लोकेन स्तुतः
सहस्रमूर्तये सहस्रपादाक्षि शिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः। श्रीसहस्रकोटियुगधारिणे नमः। ॐ नम इति। सञ्जय उवाच यत्र योगेश्वरः कृष्णो यत्र बालो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवा नीतिर्मतिर्ममः। श्रीभगवानुवाच अनन्याश्चिन्तयन्तो माये जनाः पर्युपासते तेषान्नित्यादे पारान् योगक्षेमं वहाम्यहम्। परित्राणाय साधूनां विनाशाय च दुष्कृतम्। धर्मसंस्थापनार्थाय सम्भवामि युगे युगे। आर्ताविषण्णाशिथिलाश्च भीताः घोरेषु च व्याधिषु वर्तमानाः। संकीर्त्य नारायणशब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्ति। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात्